श्रीरामदूतस्तोत्रम् रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकराळम् रं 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 रम्यते चङ्गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यम् रं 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 राक्षसान्तं सकलविशेषं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपम् खं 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 कालचक्रं सकलविशेषं रामदूतं नमामि। जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं सिद्धियोगं नतजनसदयम् आर्यपूज्याच्युताङ्गम् इं सिंहनादम् अमृतकरतलम् आदियन्त्रप्रकाशम् इं चित्स्वरूपम् सकलविशेषं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलविशेषं रामदूतं नमामि। हंसरूपं सुतनिकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरमीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंसं सकलविषयशं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकराळम् रं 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 रम्यते चङ्गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यम् रं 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 राक्षसान्तं सकलविशेषं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपम् खं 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 कालचक्रं
कालचक्रं सकलविषयशं रामदूतं नमामि। इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् सिद्धियोगं नतजनसदयम् आर्यपूज्याच्युताङ्गम् सिंहनादम् अमृतकरतलम् आदिअन्त्यप्रकाशम् चित्स्वरूपम् सकलविषयशं रामदूतं नमामि। सं साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम् सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं सावधानं सकलविषयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरमीमम् हं अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं हंसं सकलविषयशं रामदूतं नमामि। रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकराळम् रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यम् राक्षसान्तं सकलविषयशं रामदूतं नमामि। खं खड्गहस्तं विषज्वरहरं वेदाङ्गदीपम् खं खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं कल्पवृक्षं मणिमयमकुटं मायास्वरूपम् खं कालचक्रं सकलविषयशं रामदूतं नमामि। इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् सिद्धियोगं नतजनसदयम् आर्यपूज्याच्युताङ्गम् सिंहनादम् अमृतकरतलम् आदिअन्त्यप्रकाशम् चित्स्वरूपं सकलविषयशं रामदूतं नमामि। सं साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम् सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं सावधानं सकल
सकलविशेषं रामदूतं नमामि। हंसरूपं सुतनिकटमुखं सूक्ष्मसूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरमीमम् हं अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं हंसं सकलदिशयशं रामदूतं नमामि।